श्री स्वामी समर्थ जय जय स्वामी समर्थ श्री रेणुका अष्टोत्तर शतनामावली आई रेणुके नावे ओम जमदग्नी जमदग्नीप्रियाय नमः ओम राजननीये नमः ओम एकवीराय नमः ओम कालरात्रिये नमः ओम महादिप्तिये नमः ओम सिद्धविद्याय नमः ओम सरस्वतीये नमः ॐ योगिन्ये नमः ॐ सिद्धलक्ष्म्ये नमः ॐ शिवप्रियाये नमः ॐ कामदाये नमः ॐ कामजननीये नमः ॐ मातृकाये नमः ॐ मन्त्रसिद्धिदाये नमः ॐ मन्त्रसिद्धिर्महालक्ष्म नमः ॐ मातृमण्डलवल्लभाये नमः ॐ शिस्मिताय नमः ॐ योगेश्वर्ये नमः ॐ योगनिद्राये नमः ॐ योगदात्रिये नमः ॐ प्रभावतये नमः ॐ अनादन्तस्वरूपाय नमः ॐ क्रोधरूपाय नमः ॐ महागर्तये नमः ॐ श्रुतिस्मृते नमः ॐ चण्डहासाय नमः ॐ महावराय नमः ॐ महावीराय नमः ॐ महाशूराय नमः ॐ महाचापाय नमः ॐ रथस्थिताय नमः ॐ बहिर्पत्रप्रियाय नमः ॐ नादप्रियाय नमः ॐ नादलुब्धाय नमः ॐ पात्रशालिन्ये नमः ॐ ॐमालिन्ये नमः ॐ शिरोधराय नमः ॐ वरदाय नमः ॐ वरवर्ण नमः ॐ त्रिमूर्तिवेदजनये नमः ॐ वेदविद्याय नमः ॐ तपोयुक्ताय नमः ॐ तपोलक्ष्मीये नमः ॐ रक्तदन्तिकाय नमः ॐ एकलाय नमः ॐ कामाक्षिये नमः ॐ सत्परायणाय नमः ॐ वडवानलाय नमः ॐ कोबर्ये नमः ॐ नवारणाय नमः ॐ नरवल्लभाय नमः ॐ श्यामाय नमः ॐ नीलाम्बराय नमः ॐ शिवाय नमः ॐ कालिकाय नमः ॐ रेणुदूहिताय नमः ॐ शिवपुजाय नमः ॐ प्रियवन्दाय नमः ॐ चन्द्रशेखराय नमः ॐ चक्रिन्ये नमः ॐ मातृस्थानादिसंस्थानाय नमः ॐ मातृमण्डलमण्डिताय नमः ॐ मातृमण्डलशम्भुजाय नमः ॐ मातृमण्डलमध्यगाये नमः ॐ नानास्थानावतारद्याये नमः ॐ सर्वरूपाय नमः ॐ सुखाश्रयाय नमः ॐ पुण्यपापेश्वर्ये नमः ॐ भोगप्रवर्तिन्ये नमः ॐ तमरूपाय नमः ॐ कामदायिन्ये नमः ॐ मुक्तिदाये नमः ॐकारुरूपिणे नमः ॐ शौर्यदीक्षिताये नमः ॐ सर्वमङ्गलाय नमः ॐ अष्टसिद्धिप्रदाय नमः ॐ क्रूरग्रहविनाशिन्ये नमः ॐ अनुरूपाय नमः ॐ परात्पराय नमः ॐ अद्व्याय नमः ॐ अद्वयाय नमः ॐ द्वयरूपाय नमः ॐ प्रपञ्चरहिताय नमः ॐ स्थूलसूक्ष्माय नमः ॐ ब्रह्मसूताय नमः ॐ हिरण्यगर्भरूपाय नमः ॐ परब्रह्मस्वरूपिणे नमः ॐ विश्वबीजाय नमः ॐ निरञ्जनाय नमः ॐ अतुलाय नमः ॐ कर्मरूपाय नमः ॐ परिघायुधाय नमः ॐ पुण्यकर्ये नमः ॐ रक्तचन्दनचर्चिताय नमः ॐ रक्तदंष्टाय नमः ॐ तीक्ष्णरक्तनखाय नमः ओं भयप्रदाय नम महामृत्यु महामृत्युविनानाशि नम ओम सूरस्तुताय नम नवनाग नवनागसूरपिणिये नम ओम कल्पातीताय नम ओम शिवस्तिताय नम ओम सिंहगा नम ओम त्रिशूलधारिने नम ओम कालशक्तिये नम ओम शिवशक्तिये नम ओम गुहरू नम ओम सर्वार्थदायिने नम ॐ मातापुरनिवासिनीये नमः श्रीरेणुका अष्टोत्तरशतनामावली सम्पूर्णं श्रीस्वामी समर्थ